इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी अद्य नवदिल्ल्यां जापानदेशस्य प्रधानमन्त्री फुमियो किशिदा इत्यनेन सह द्विपक्षीय प्रतिनिधिमण्डलस्य वार्ताम् अकरोत्। प्रवर्तन निदेशालयेन तेलंगानाराज्यस्य मुख्यमन्त्रिणः के चन्द्रशेखर रावस्य पुत्रीं के कविता इत्यनया दिल्ली आसवनीतौ धनवञ्चन सम्बन्धी प्रश्नाः क्रियन्ते। नेपालस्य उपराष्ट्रपतिरूपेण रामसहाय प्रसाद यादवः शपथग्रहणं कृतवान्। अपि च G20 सम्मेलनान्तर्गतं दीर्घकालिक आर्थिक कार्यसमूहस्य द्वितीया दिनत्रयात्मिका संगोष्ठी श्वः राजस्थानस्य उदयपुरे प्रारप्स्यते। प्रधानमन्त्री नरेन्द्रमोदी अद्य नवदिल्ल्यां जापानदेशस्य प्रधानमन्त्री फुमियो किशिदा इत्यनेन सह द्विपक्षीय प्रतिनिधिमण्डलस्तरस्य वार्ताम् अकरोत्। वार्तायाः अनन्तरं स्ववक्तव्ये श्रीमोदी प्रोक्तवान् यत् अस्योपवेशनस्य उद्देश्यं वैश्विक दक्षिणस्य स्वरस्य समर्थनं भारत जापानयोः परस्पर सम्बन्धं च सुदृढं कर्तुं च अस्ति। सः सबलं प्रोक्तवान् यत् भारतस्य G20 नेतृत्वस्य महत्वपूर्ण स्तम्भः वैश्विक दक्षिणस्य प्राथमिकतानां स्वराय समर्थ प्रदानमस्ति। सः अवदत् यत् या संस्कृतिः वसुधैव कुटुम्बकम् इत्यस्मिन् विश्वासं करोति सा सर्वान् सहैव नेतुं विश्वासं करोति। श्रीमोदी अवोचत् यत् अयं वर्षः अद्वितीयः अस्ति यतः भारतं G20 संघस्य अध्यक्षतां जापानं च G7 संघस्य अध्यक्षतां करोति। अतः स्वस्व प्राथमिकताः हितान् चाधिकृत्य सम्मेल्य कार्यं कर्तुं उत्तमः अवसरः अस्ति। अवधेयं यत् 1990-2000 भारत जापान प्रतिस्पर्धा सहकार्यम् इत्येतत् संस्थापितम्। श्रीमोदी उक्तवान् यत् अस्यान्तर्गतं द्वयोः देशयोः मध्ये खाद्य प्रसंस्करण विषयेषु सूक्ष्म लघु मध्यम उद्योगेषु च ध्यानं दत्तमस्ति। सः आशां प्रकटितवान् यत् द्वयोः देशयोः मध्ये विचार विमर्शयोः परामर्शस्य च प्रक्रिया निरन्तरं भविष्यति। भारत जापान सम्बन्धाः नवीनशिखरं प्राप्स्यति। भारत जापानयोः मध्ये पर्यटन विनिमय वर्षं 2023 इत्यस्य विषयः अस्ति कनेक्टिंग द हिमालयाज विद माउंट फ्यूजी। भारत जापानयोः मध्ये विशेष रणनीतिक वैश्विक सुदृढीकरणम् इत्यनेन भारत प्रशान्त क्षेत्रे शान्तिं समृद्धिं स्थिरतां च प्रवर्धयति। प्रधानमन्त्री मोदी अस्मिन् वर्षे जापानदेशे जायमानाय G7 शिखर सम्मेलने आमन्त्रितं कर्तुं किशिदा महोदयाय धन्यवादं दत्तवान्। उपवेशनावधौ द्वावेव पक्षौ हिन्द प्रशान्त क्षेत्रे शान्तिं समृद्धिं स्थिरतां च वर्धयितुं भारत जापान सहकार्यस्य भूमिकां समेत्य परस्पर हितानां क्षेत्रीय वैश्विक प्रकरणान् आलक्ष्य चर्चां कृतवन्तौ। अर्थव्यवस्था वाणिज्य जलवायु ऊर्जा रक्षा सुरक्षा कौशल प्रभृतिषु क्षेत्रेषु सहयोगे ध्यान प्रदानादि विषयाः द्वयोः देशयोः मध्ये जातोपवेशनस्य व्यापक संकल्पेषु उद्देश्येषु च सम्मिलिताः आसन्। जापानदेशस्य प्रधानमन्त्री अद्य प्रातः द्विदिवसीय भारतयात्रायां नवदिल्लीं सम्प्राप्तवान्। प्रधानमन्त्रित्वेन तस्य द्वितीया भारतयात्रा अस्ति। प्रवर्तन निदेशालयेन तेलंगानाराज्यस्य मुख्यमन्त्रिणः के चन्द्रशेखर रावस्य पुत्रीं के कविता इत्यनया दिल्ली आसवनीतौ धनवञ्चन सम्बन्धी प्रश्नाः क्रियन्ते। सा अद्य दिल्ल्यां प्रवर्तन निदेशालयस्य समक्षे प्रस्तुता जाता। इतः पूर्वम् अन्वेषण विभागेन मार्च 16 दिनांके दिल्ली आसवनीतौ धनवञ्चन सम्बन्धं कथित अनियमिततायाः प्रकरणे तस्यै समन इति उपप्रेषं प्रेषितमासीत्। किन्तु सा उच्चतमन्यायालये याचिकायाः विलम्बकारणेन प्रस्तुता न आसीत्। नेपालस्य काठमाण्डौ विशेष समारोहे नवनिर्वाचित उपराष्ट्रपतिः रामसहाय प्रसाद यादवः शपथग्रहणं कृतवान्। नेपालस्य राष्ट्रपतिः रामचन्द्र पौडेलः तस्मै राष्ट्रपति कार्यालये शीतल निवासे पदस्य एवं गोपनीयतायै शपथवचनं स्वीकारितवान्। अस्मिन् शपथ समारोहे नेपालस्य प्रधानमन्त्री पुष्पकमल दहल प्रचण्डः सभापतिः देवराज घिमिरे नेशनल असेम्बली इत्यस्य प्रमुखः गणेश तिमलसिना पूर्व राष्ट्रपतिः डॉ रामवरण यादवः निवर्तमानः उपराष्ट्रपतिः नन्दबहादुर पुन च उपस्थिताः आसन्।
संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर इति चलदूरभाषतन्त्रांशे अपि उपलब्धो भविष्यति। जी20 सम्मेलनान्तर्गतं दीर्घकालिक आर्थिक कार्यसमूहस्य द्वितीया दिनत्रयात्मिका संगोष्ठी श्वः राजस्थानस्य उदयपुरे प्रारप्स्यते। अयं कार्यक्रमः फतेह सागर निर्झर तटे रेडिसन ब्लू होटल इत्यत्र आयोजितः भविष्यति। अस्मिन् सम्मेलने जी20 समूहस्य सदस्य देशाः अतिथिदेशाः अथ विभिन्न अन्ताराष्ट्रिय संघटनानां शताधिकाः प्रतिनिधयः भागं ग्रहीष्यन्ति। मेवाड़ीशैल्याम् अतिथीनां स्वागतं करिष्यते। जी20 कार्यप्रणाल्याम् अस्य दीर्घकालिक आर्थिक कार्यसमूहस्य भूमिका महत्वपूर्णा वर्तते। अस्य उद्देश्यमस्ति यत् स्थायि वित्तीय व्यवस्थापनं येन हि वैश्विक विकासस्य स्थिरतायाश्च सुनिश्चितीकरणम्। अद्य सर्वकारेण उक्तं यत् मार्च 14 तिथिं यावत् ई श्रम पोर्टल इत्यत्र 28.66 कोटिभ्योऽपि अधिकाः असंघटिताः श्रमिकाः पंजीकरणं कृतवन्तः। श्रमोद्योगमन्त्री श्रीभूपेन्द्रयादवः लोकसभायां लिखित उत्तरे उक्तवान् यत् ई श्रम पंजीकरणं सर्वेषाम् असंघटितानां प्रवासीनां च स्वघोषणा आधारेण भवति। सः सदनं सूचितवान् यत् ई श्रम पंजीकरणकर्तृभ्यः सामाजिक सुरक्षा योजनानां लाभार्थम् इदम् ई श्रम पोर्टल प्रधानमन्त्री श्रम योगी मानधन पोर्टल इत्यनेन सह एकीकृतमस्ति। असंगठित प्रवासी श्रमिकानां व्यापकं राष्ट्रिय दत्तांशकोशं निर्मातुं श्रमोद्योगमन्त्रालयेन 21.2 वर्षे अगस्त 26 ई श्रम पोर्टल प्रारब्धमासीत्। महिला प्रीमियर क्रिकेट स्पर्धायां ब्रेब्रॉन स्टेडियम इत्यत्र गुजरात जॉयंट्स यूपी वॉरियर्स दलयोः मध्ये क्रीडा प्रचलति। वार्ता निर्माण पर्यन्तं प्रथम चक्रे गुजरात जॉइंट दलम विनिश्चिते 20 कन्दुक क्षेप चक्रे 6 क्रीडकहानौ 870 धावनांकान समर्जयत। अन्यत्र नवी मुंबय्याः डॉ डी वाई पाटिल स्टेडियम इत्यत्र सायं 7:30 मुंबई इंडियंस डेली कैपिटल दलेन सह स्पर्धिष्यते। संसदः द्वयोः सदनयोः अद्यापि लोकतन्त्रम् अभिलक्ष्य राहुलगांधी इत्यस्य प्रत्यारोपान् अदाणीसमूह प्रकरणाञ्चाभिलक्ष्य गतिरोधः प्रवर्तितः। लोकसभायाः कार्याचरणं पुनः अपराह्णे 2 समारब्धम्। उपवेशनस्य आरम्भसमये एव लोकसभायां सत्तारूढदलानां सदस्याः राहुलगांधिना कृतानां टिप्पणीनां विरुध्य तेन क्षमायाचनं च विधातुं सम्प्रार्थयन्तः उद्घोषं कृतवन्तः। तथैव कांग्रेस डीएमके एनसीपी इत्यादिभि सह अन्य दलानां सदस्याः अपि अदाणी समूहस्य प्रकरणस्य अन्वीक्षणम् असंयुक्त संसदीय समित्या कारयितुं हठपूर्वकं याचितवन्तः। लोकसभाध्यक्षः ओम बिरला सदस्यान् वारंवारं संसदीय कार्याचरणं प्रवर्तयितुं याचितवान्, परञ्च निरन्तर कोलाहलं प्रचलति स्म। सदनस्य कार्याचरणं 2 यावत् स्थगितं कृतम्। राज्यसभायामपि समाना एव परिस्थिति दृग्गोचरीभूता। अद्य प्रातः यदा सदनस्य उपवेशनं समारब्धम् तदा सभापतिः जगदीप धनकड़ः अदाणी समूह प्रकरणं विविधान्य प्रकरणानि च विरुध्य विपक्षिसदस्यैः समुपस्थिताय स्थगन प्रस्तावाय अनुमतिं न दत्तवान्। कांग्रेस डीएमके टीएमसी वामदलानि आम आदमी पार्टी इत्यादिभि सह अन्यदलैः हठपूर्वकं याचना कुर्वता विरोधः प्रकटितः। कोलाहल मध्ये सदनं 2 यावत् स्थगितं कृतम्। एवमेव 6 अपि द्वयोः सदनयोः सर्वकार विपक्षयोः च मध्ये परस्पर गतिरोध द्रष्टुम् अमिलत्। विदेश सचिवः विनय मोहन क्वात्रा अद्य उक्तवान् यत् प्रधानमन्त्री नरेन्द्र मोदी जापानस्य प्रधानमन्त्री फुमियो किशिदा इत्यनयोः मध्ये द्विपक्षीय वार्तायाः अनन्तरं भारत जापानयोः मध्ये 2 सन्धिपत्रे हस्ताक्षरिते। अनयोः सन्धिपत्रयोः जापानी भाषायां सहकार्य ज्ञापनस्य नवीकरणं मुम्बई अहमदाबाद उच्चगति रेल परियोजनाये 300 अरबुद रूप्यकाणां कृते जायका ऋणस्य आदान प्रदानादि विषया च अन्तर्भवन्ति। अद्य अपराह्णे नवदिल्ल्यां वार्ताहरान् गापयन् क्वात्रा महोदया इदम् अवदत् इति वार्ताः।